द्वितीयोऽध्यायः सृष्टिवर्णनम् कलिविधिसंवादः दीपकस्य गुरुसेवा। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीदत्तात्रेयाय नमः। त्रिमूर्तिराजः स गुरुर्ममाजः कृष्णातटे योऽस्ति सुदीप्तपुञ्जः। आनन्दलीलां दधतेऽत्र भक्ताः स्वर्गे सुरास्तां स्पृहयन्त्यभक्ताः। ध्यायन् गुरुपदं गच्छन् संस्तुवन्नामधारकः अतिश्रान्तो वृक्षमूले खिन्नः सुश्वापमूर्च्छितः। क्षणं सनिद्रितो भूत्वा गुरुं स्वप्नेऽप्यचिन्तयत्। श्रीगुरुश्चिन्तितोऽनन्तो दयाब्धिः स्वं व्यदर्शयत्। भस्मलिप्तो जटाधारी व्याघ्रचर्मधरो वरः एवं रूप उपागत्य तस्य दृष्टिपथे स्थितः। नामधारकमागत्य ललाटे तस्य भस्म च धारयित्वा समाश्वास्य दधौ शीर्ष्ण्यभयङ्करम्। इति स्वप्ने विलोक्यैष प्रबुद्धो नामधारकः दिश आलोक्य तं स्मृत्वा विस्मयं परमं ययौ। स्वप्ने विलोकितां मूर्तिं मनसा चिन्तयंस्तदा गच्छन् स चाग्रतोऽद्राक्षीत् प्रत्यक्षं तं तथैव च। योगीश्वरं समालोक्य साष्टाङ्गं प्रणिपत्यतम्। कृपां कुरु कृपासिन्धो त्वं हि माता पिता मम। जय योगाधीश जय त्वमज्ञानतमोहरः। आत्मज्योतिः प्रकाशश्च सिद्धयोगी कृपानिधिः। तव दर्शनमात्रेण दुरितं मे द्रुतं गतम्। मम त्वं तारको यस्मात् स्वामिन् प्राप्तोऽसि सङ्कटे। कृपया कृपणं भक्तमागतोऽस्ति कुतो भवान्। किं नाम भवतस्थानं क्व निवासो ब्रवीतु माम्। सप्राह सिद्धोऽहं योगी तीर्थाटनरतो भुवि। श्रीगुरुर्नः प्रसिद्धोऽस्ति श्रीनृसिंहसरस्वती। गन्धर्वाख्यं पुरं भीमामरजासङ्गमेऽस्ति तत्। यस्य स्थानं त्रिमूर्त्यात्मा स नृसिंहसरस्वती। स त्रिमूर्त्यवतारोऽत्र लोके भक्तावनाय हि। भवसागरतारं यं सदा ध्यायन्ति योगिनः। सद्गुरुः सकृपासिन्धुर्भक्तानां वरदः सदा। यो दत्ते भक्तशिष्येभ्यः सर्वसौख्यं श्रियं मुदम्। तद्भक्तानां कुतो दैन्यं श्रीरखण्डात्र तिष्ठति। पूर्णागोधनधान्याद्यैस्तेनन्दं त्यष्टसिद्धिभिः। इति प्रगल्भं तद्वाक्यं श्रुत्वा सौ नामधारकः प्राहाहमस्मि तस्मैव श्रीगुरोश्चिन्तकः सदा। बिरुदावलयस्तस्य कीर्तिश्चापि तथा श्रुता। पारम्पर्याप्तभक्तिं मां सकष्टार्तं न पश्यति। अद्य त्वं तारकोऽस्माकं
जाता मे सङ्गतिस्ततः निःसंशयं कथय मे प्रसादो न कुतो गुरोः उवाच सिद्धस्तं विप्र सावधानमनः शृणु कृपां वर्षति सर्वत्र भक्तवत्सलसद्गुरुः यत्र स्थिता कृपा तस्य क्व दैन्यं तत्र तत्कुले वशा भवन्ति देवाः स कलिकालजयी भवेत् ईदृशं गुरुमापूज्य कथं दैन्यं प्रभाषसे जाने ते संशयाविष्टं चित्तं कष्टं ततस्तव त्रिमूर्तिः श्रीगुरुरिति श्रद्धावानिष्टभाग् भवेत् एकभावाय भक्ताय सदद्यादखिलान् वरान् कुपितो यदि दैत्यारिस्त्रिपुरारिरथापि वा ततोऽपि भक्तमात्मीयं श्रीगुरुः परिरक्षति यस्मै कस्मै कदाचित्तु गुरुः कुप्येत चेत्तदा रक्षितुं तं न शक्नोति माधवो वाप्युमाधवः इति श्रुत्वा वचस्तस्य सिद्धस्य चरणद्वयम् धृत्वा प्रणम्य भावेन विनयावनतो वदत् स्वामिन्नेतत्तव वचः श्रुत्वा मे संशयोऽभवत् गुरुः कथं त्रिमूर्त्यात्मा ब्रह्मविष्णुशिवात्मकः देवे रुष्टे गुरुस्त्राता गुरौ रुष्टेन कोऽप्यदः वदकस्य वचश्छिन्धि द्वैधं चित्तं स्थिरीकुरु इति तेन नमस्कृत्य सम्पृष्टः सिद्धयोगिराट् अभिनन्द्य वचस्तस्य तमाह सकृपानिधिः नामधारकसद्बुद्धे साधु पृष्टं त्वया शृणु अत्र साक्षी वेदवाद आदितः कथयामि ते चतुरानन उत्पन्नो विष्णोर्नाभेस्तदास्यतः वेदाश्चत्वार उदिताः पुराणान्यभवंस्ततः अष्टादश पुराणानां मध्ये यस्तु सविस्तरं पुराणं ब्रह्मवैवर्तं प्रख्यातं भुवनत्रये द्वापरान्ते भवद्विष्णुर्व्यासो नारायणः स्वयं प्रकाशायामास भूमौ पुराणान्यखिलेष्टकृत् शिष्यादिद्वारतो व्यासाद्विस्तृतानीहतानि तु ततो यथामतिकथा श्रुता ते कथ्यते मया कलिः प्रपच्छ लोकेशं विस्तरेण गुरोः कथाम् तस्मै स कथयामास महिमानं गुरोर्विधिः इति सिद्धवचः श्रुत्वा प्रणम्य पुनरप्यसौ विनयावनतो भूत्वा पृष्टवान् नामधारकः जय सिद्धमहायोगीन् अज्ञानध्वान्तभास्कर सङ्गतोऽसि कृपासिन्धुर्भवसागरतारकः ब्रह्मदेवेन कलये किमर्थं महिमा गुरोः कथितस्तमपि प्राज्ञ मह्यं कथय विस्तरात् सिद्ध आह शृणुष्वार्य कल्पो नैमित्तिको भवत् वटपत्रे तदा विष्णुः शयानः कल्पसागरे नारायणो व्यक्तमूर्तिः कल्पे वाराहसंज्ञके मयि लीनां पुनः सृष्टिं स्रक्ष्ये तद्दैव भुक्तये
इति प्रपञ्चरचनां कर्तुमाधाय मानसे योगनिद्रां विहायादिपुरुषः पूर्वसर्गवित् नारायणस्य बुद्धस्य जगदुत्पादने मतिः सञ्जाता नाभिकमलं प्रादुश्चक्रे सलोकसृट् तन्नाभिपद्मादुदितो ब्रह्मदेवाश्चतुर्दिशः आलोकयन्न मनसा समभूच्चतुराननः स्वगतं प्राह स ब्रह्मा मत्तो नान्योपरो बली नेक्षेण्यं कमपीहास्मि समर्थो बलवानिति तदा प्रहस्यतं गाढवाचा नारायणोऽब्रवीत् अहमस्मि महाविष्णुः पितरं तव मां भज इति श्रुत्वा विलोक्याधः श्रीविष्णुं प्रेक्ष्य चात्मभूः नमस्कृत्वा चिरतरं तं तुष्टावाम्बुजासनः तेन स्तोत्रेण सन्तुष्टो नारायण उवाच तं ममाज्ञां शिरसा धृत्वा सृष्टिं रचय पुत्रक ब्रह्मोचे सृष्टिरचनारीतिं विष्णो न वेद्म्यहम् न दृष्टा सृष्टिरचना विष्णोस्रक्ष्ये कथं वद ब्रह्मणो वचनं श्रुत्वा तुष्टो नारायणो वदत् वेदान् गृहाणारचय तदुक्तविधिना पुनः वेदेऽस्ति सृष्टिरचना विचारस्तेन मानद लीनां विरिञ्चेतां सृष्टिं यथा पूर्वं प्रकाशय वेदो नादिसृष्टिमार्गदर्शको दर्पणोपमः तमादायाखिलां सृष्टिं सावधानतया सृज वेदोदितेन मार्गेण त्वमश्रान्तं सृजाखिलम् इत्युवाच हृषीकेशस्तथेत्युक्त्वापि सोऽसृजत् ततः प्रजाः प्रजानाथः ससर्ज सचराचरम् उद्भिज्जानण्डजांश्चैव स्वेदजांश्च जरायुजान् श्रीविष्णोराज्ञया धात्रा सर्वं सृष्टमशेषतः त्रैलोक्यम् ईशशक्त्या युग्यथा व्यासेन वर्णितम् नारायणेनाख्यातानि वेदव्यासेन विस्तरात् 18 पुराणानि ख्यातानि जगतीतले तन्मध्ये ब्रह्मवैवर्तपुराणं सूतसूनुना कथितं शौनकादिभ्यस्तत्रेयं सद्गुरोः कथा सनकादीन् ब्रह्मनिष्ठान् सृष्ट्वाग्रे सृष्टिवर्धकान् मरीच्यादीन् मानसांश्च ससर्ज चतुराननः अमरानसुरांश्चापि ससर्ज द्रुहिणस्ततः स्ववर्णाश्रमधर्मादिसहितान् ब्राह्मणादिकान्
कृतं त्रेतायुगं चैव द्वापरं कलिसंज्ञितम् उत्पाद्यैकैकमाहूय पृथिव्यै प्रैरयद्विधिः पूर्वं कृतयुगं ब्रह्मा समाहूयाब्रवीदिदम् ममाज्ञया भुवं गत्वा स्वगुणान् सम्प्रकाशय एवं ब्रह्मवचः श्रुत्वा सत्यरूपं कृतं युगम् भुवं गन्तुं प्रतस्थे तल्लक्षणं शृणु सादरम् कदाप्यसत्यं नो वेद वैराग्यज्ञानसंयुतम् यज्ञोपवीताभरणमक्षस्रक्करकङ्कणम् एवं रूपं कृतयुगं न त पूर्वाङ्गमब्रवीत् ब्रह्मन् मां प्रेरयस्यद्य कथं यास्ये महीतलम् महीतले नरा ब्रह्मन् प्रायशो सत्यभाषणाः निन्दापवादनिरताः शठास्तेभ्यो बिभेम्यहम् श्रुत्वा तद्वचनं प्राह ब्रह्मा कृतयुगत्वया खखखाष्टद्विसप्तैकमिताब्दान् स्थेयमेव हि तुभ्यं कष्टं न दास्यामि प्रेरयिष्ये परं युगम् सावधानतया स्थेयमिति तत्प्रैरयद्विधिः व्यतीते नियते काले तस्य त्रेतायुगं विधिः समाहूय जगत्स्रष्टा तदिदं वाक्यमब्रवीत् त्रेतायुगस्य लक्ष्मापि शृणु वक्ष्यामि सादरम् भोगैः पुष्टातनुस्तस्य सामग्री याज्ञिकीकरे त्रेतायुगे द्विजास्तस्मात् यागहोमरताः सदा कर्ममार्गेण गन्तारः धर्मशास्त्रविदः सदा त्रेतायुगं वृषधरं धर्मशास्त्रप्रवर्तकम् खखषष्टिनवादित्यमिताब्दान् तदुवासकौ ततो ब्रह्मा समाहूय मिश्ररूपधरं परम् द्वापरं प्राह तस्यापि लक्षणानि निबोध मे खड्गखट्वाङ्गचापेषु शस्त्राढ्यकरपल्लवः द्वापरम् उग्रता शान्तिदयानैष्ठुर्यसंयुतः सहितः पुण्यपापाभ्यां तृतीयं युगमीदृशम् ब्रह्मा प्राह भुवं गत्वा कञ्चित् कालं स्थितिं कुरु खखखाब्धिषडष्टाब्दकालः पूर्णोऽस्य चाभवत् ततो ब्रह्मा समाहूय कलिं प्राहमलिं लुचम् शृणुष्व लक्षणं तस्य मलिनस्य कलेर्द्विज ब्रह्मणः पुरतः प्राप्तः कलिः स च कलिप्रियः विचारहीनः पिशाचवदनोऽधोमुखो शुचिः गच्छन् पदे पदे चापि प्रस्खलन् सखलप्रियः क्रूरो विरागरहितः कलहद्वेषसंयुतः धृत्वा वामेन हस्तेन सुदृढं लिङ्गमात्मनः जिह्वां दक्षकरेणापि धृत्वा नृत्यन्मुदा तदा दोषपूर्वस्तुतिकरः
पापैरपि समन्वितः प्रहसन् प्ररुदन् शश्वत् चेष्टां मर्कटवच्चरन् प्राहाग्रे ब्रह्मणस्थित्वा किमाज्ञापयसीति तम् दृष्ट्वा पिशाचरूपं तं प्रहस्य विधिरब्रवीत् कले किमर्थं हस्ताभ्यां जिह्वालिङ्गे त्वया धृते सप्राहलिङ्गजिह्वाभ्यामेताभ्यां सकलान् जनान् जेष्यामिति प्रतिज्ञातं स्वभावोऽयं मम प्रभो जैह्योपस्थसुखासक्त्या जेष्यामीत्यत एव मे जिह्वालिङ्गे धृते क्वापि न बिभेमि स्वभावतः इति श्रुत्वा कलेर्वाक्यं ब्रह्मदेव उवाच तं कञ्चित्कालं भुवं गत्वा प्रकाशं कुरु चात्मनः कलिः प्राहविधे भूमौ किमर्थं प्रेरयस्यहो स्वभावं ते ग्रतो वच्मि दुर्गुणानपि मे शृणु छेत्ताहं धर्मसेतूनां निस्त्रपोऽहं निरङ्कुशः निद्राकलहशोकाद्याः सदा सन्ति ममाग्रतः परद्रव्यहरोऽन्यस्त्रीहरो मे भ्रातरौ मतौ प्रपञ्चदम्भमात्सर्यकर्ता प्राणसखो मम यतयस्ते मम प्राणा दाम्भिकाये बका इव सममात्मा यश्छलेन भूतद्रोहीह जीवति नातः परं परं मित्रं मम जीवसमं विभो ये पुण्यकारिणो लोकास्ते सर्वे मम शत्रवः ब्रह्मा प्राह ममादेशं कले धेहि स्वके गले कलौ युगे मनुष्याणां परमायुष्यतं मतं युगान्तरे तु बहुलं तपोनुष्ठानतस्तदा नृभिः कतिपयाहोभिः कष्टेनासादितं पदम् एवं त्वयि न मर्त्यानामिह स्वल्पायुषां द्रुतं भक्त्या परेश भजनमात्रेणापि कृतार्थता युगान्तरे नृणामायुर्बाहुल्याद्दीर्घकालतः तपोनुष्ठानसंसिद्धिः कष्टेन न तथा त्वयि ये ब्रह्मज्ञानिनः पुण्यकारिणो देवसेवकाः मा विघ्नं कुरु तेषां त्वं साहाय्यं कुरु शीघ्रद इति श्रुत्वा विधेर्वाक्यं नमस्कृत्याब्रवीत् कलिः स्वामिन् ये कथिता लोकास्ते लोका मम वैरिणः यत्रे मे वैरिणस्तत्र क्षितौ मे गमनं कथम् तेषां श्रवणमात्राच्च बिभेमि भृशदुःखितः भूमण्डले विशेषेण खण्डे भारतसंज्ञके सन्ति पुण्यजना घ्नन्ति ते मां तत्र कथं गतिः इति श्रुत्वा कलेर्वाक्यं हसन् ब्रह्मा तमाह च त्वं कालात्मानमाश्रित्य कले तिष्ठाचलाचले
छिनत्ति स्वगुणेनैष सर्वेषां धर्मवासनां पुण्यात्मनोऽपि महतो भवेत् पापे मतिस्ततः कलिः प्राह शृणु ब्रह्मन् वैरिणो मे विशेषतः भूमण्डले सुविमले तीर्थादौ निवसन्ति ये शिवोपासका विष्णुध्याननिष्ठाश्च धार्मिकाः उपद्रवन्ति मां ते तु तेषु मे न कृपा भवेत् अन्येऽपि वैरिणः सन्ति गङ्गातीरविहारिणः वाराणसीवासिनो ये धर्मं तत्र कुर्वते तीर्थानि पर्यटन्तीह पुराणश्रवणादराः ध्याननिष्ठा दानरताः ये च ते मम वैरिणः येषां मनसि शान्तिस्ते वैरिणो मे प्रजापते अदाम्भिकान् पुण्यशीलान् दृष्ट्वा मे वेपथुर्भवेत् नासाग्रदृष्टयो ये च जपानुष्ठानतत्पराः दृष्ट्या दृष्ट्वापि तान् प्राणा मम यास्यन्ति भाति मे स्त्रीपुत्रस्नेहसम्बद्धा ये मायाजालवेष्टिताः तेषामुपरि मे प्रीतिः त इष्टाः परमा मम दूषयन्ति श्रुतिः शास्त्रं भेदाद्धरिहरौ च ये पश्यन्ति तौ द्विषन्तीह त आप्ताः परमा मम भजन्ति ये हरिहरौ सर्वदा विजितेन्द्रियाः ये रागद्वेषरहिताः तेभ्यो मम दरः परः ब्रह्मा प्राहकले भूमौ त्वत्प्रकाशो भविष्यति गतिमात्रेण ते लोका वर्तिष्यन्ते त्वदिच्छया तेषां मध्ये पुण्यवन्तो भविष्यन्ति क्वचिन्नराः मा विघ्नं कुरु तेषां त्वं संचरैवं महीतले इत्येतद्ब्रह्मणो वाक्यं कलिश्रुत्वा करद्वयम् सन्धाय स पुनः प्राह विनयावनतो विधिं स्वभावो मम दुर्वृत्तेः कथमेवं भविष्यति स्वामिन् धर्मेण तु कथं सङ्गतिर्मम मां वद एवं कलेर्वच श्रुत्वा प्रहस्य विधिरब्रवीत् निवासोपायमवनौ शृणु कालमलात्मक त्वं कालमलसाहाय्यादधर्मस्य च गच्छगाम् ततो विज्ञातमार्गस्त्वं निर्भयं प्रचरिष्यसि निर्मला ये जनाः क्वापि तव ते सन्तु वैरिणः इष्टास्तव भविष्यन्ति येन रामलदूषिताः येषां मध्ये नरः कश्चित् पुण्यवांस्त्वां सजेष्यति प्रायशो भूतले लोका भविष्यन्ति वशे तव इति ब्रह्मवच श्रुत्वा कलिर्नत्वा वदत् पुनः एवं श्रुत्वापि न मनः क्षमं गन्तुं क्षितिं मम एवं कलेस्तु सकलं साशङ्कं नामधारक श्रुत्वा वाक्यं विधिः प्राह सावधानमनाः शृणु धैर्यं धृत्वा मनसि ये शुद्धा बुद्धाश्चरन्ति तान्
त्वद्दोषास्पर्शयिष्यन्ति न तथा लोभवर्जितान् ये सेवन्ते हरिहरावभेदेन गुरूनपि एकाशीवासिनस्तेषु त्वद्दोषाः प्रभवो न हि ये विप्रसेवका लोका ये माता पितृसेवकाः कपिला गोर्चकास्तेषु त्वद्दोषाः प्रभवो न हि शैवान्वा वैष्णवान्वापि तुलसीपूजकान् कले मदज्ञां शिरसा धृत्वा कदाप्येतान्न पीडय गुरुसेवारतांश्चैव पुराणश्रवणादरान् स्वधर्मनिरतांश्चैव कदाप्येतान्न पीडय श्रुतिस्मृतिपुराणज्ञान् धर्मज्ञांश्च विवेकिनः गुरुभक्तान् विशेषेण कले त्वं नैव पीडय कलिर्जगाद भगवन् ब्रह्मन् मां वद को गुरुः गुरुस्वरूपं कथय प्रसादाद्विस्तरेण मे इति श्रुत्वा कलेर्वाक्यं ब्रह्मा प्राह प्रसन्नधीः कले शृणु प्रवक्ष्यामि गुरुमाहात्म्यमुत्तमम् गकारसिद्धिदः प्रोक्तो रेपः पापस्य दाहकः उकारो विष्णुरव्यक्तस्त्रितयात्मा गुरुस्मृतः गणेशो वह्नियुक्तश्च विष्णुना च समन्वितः वर्णद्वयात्मको मन्त्रश्चतुर्वर्गफलप्रदः गणेशसंज्ञो गकारो वह्निसंज्ञो रकारकः विष्णुसंज्ञ उकारः स्यात् एवं गुरुरिति स्फुटम् गुरुः पिता गुरुर्माता गुरुरेव परः शिवः ईश्वरो यदि कुप्येत गुरु रक्षति तं तदा यदा कदाचित् शिष्याय गुरुः कुप्येत दैवतः परिरक्षितुमीशानः तं न शक्नोति सर्वथा गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुरेव महेश्वरः गुरुरेव परं ब्रह्म तस्माद् गुरुमुपाश्रयेत् ब्रह्मत्वेनोत्पादकत्वादविद्यादेश्च तारणात् भवसंहारकत्वाच्च गुरुस्त्र्यात्मा तमाश्रयेत् हरौ प्रसन्नेऽपि हि वैष्णवा जनाः सम्प्रार्थयन्ते गुरुभक्तिमव्ययाम् गुरौ प्रसन्ने जगतामधीश्वरो जनार्दनस्तुष्यति सर्वसिद्धिदः यदि प्रसन्न ईशानः सद्गुरुर्नैव तुष्यति गुरौ प्रसन्न आसन्न ईशानस्तस्य धीमतः अत एव गुरुं भक्त्या शास्त्रमार्गेण यो भजेत् सज्ज्योतिरूपभाक्तीर्थव्रतयोग तपोर्थभाक् वर्णाश्रमवृषाचार सद्विवेकक्रियापथम् भक्तिं विरक्तिं मुक्तिं च तस्य दर्शयते गुरुः इति श्रुत्वा विधेर्वाक्यं पप्रच्छ प्रणतः कलिः सर्वदेव समानोऽसौ कुतो जातो गुरुर्वद ब्रह्मा तमाह वक्ष्यामि विस्तरेण यथा तथम् शृणुष्वैकाग्रचित्तेन पारो लभ्यो गुरं विना
गुरुं विना न श्रवणं भवेद्यस्यापि कस्यचित् विना सत्शास्त्रश्रवणात् त्वद्भयान्मुच्यते कथम् गुरोर्विना न श्रवणं स्वबुद्ध्या तत्त्वतो भवेत् शास्त्राणि सुलभान्येव श्रवणे सुलभे सति शास्त्रतत्त्वेव बुद्धे तु संसारतरणं स्वतः गुरुः प्रकाशकस्तस्मात् ज्योतिरूपप्रदर्शकः गुरुसेवनया सर्वा सिद्धिर्जाता पुरा कले गुरुशिष्यकथामेतामभिधास्यामि ते कले पुरा गोदावरीतीर आश्रमोऽङ्गिरसो महान् नानावृक्षलताकीर्णः पुण्यारण्यमृगान्वितः यत्र ब्रह्मर्षिमुख्यास्तु सुव्रतास्तपसि स्थिताः तत्रैको वेदधर्माख्यः पैलपुत्रो द्विजोत्तमः तच्छिष्यास्तत्परा आसन् श्रुतिः सच्छास्त्रपाठकाः तेषां मध्ये दीपकाख्यः शिष्याग्र्यो वेदधर्मणः वेदधर्मापि तद्भावपरीक्षायै कदाचन शिष्यान्नमस्तानाहूय सन्तोषेणाभिनन्द्यतान् स गुरुः प्राह भो शिष्याः किञ्चित् पृच्छामि वोऽधुना यदि वोऽस्ति मयि प्रीतिर्मद्वाक्यं शृणुताधुना शिष्या ऊचुर्गुरो स्वामिन् अस्माकं तारको भवान् शिरसाङ्गीकरिष्यामो भवदाज्ञां न संशयः गुरुवाक्यातिचारी सरौरवं नरकं व्रजेत् गुरुवाक्यमकुर्वाणो मायासिन्धौ समज्जति ततो न विन्दति गतिं दुर्गतिं याति सोऽधमः तारको गुरुरेवातो भक्तस्य श्रुतिसम्मतः इति श्रुत्वा वचस्तेषां वेदधर्मातिहर्षितः दीपकप्रमुखान् शिष्यान् इदं वचनमब्रवीत् शिष्या शृणुत मे वाक्यमस्ति पूर्वार्जितं मम जन्मान्तरसहस्रेषु महापापं तु यत्कृतम् तपोनुष्ठानधर्मेण बहु प्रक्षालितं मया प्रारब्धमवशिष्टं न नश्येद्भोगं विना तु तत् तपसोपेक्षितमपि मोक्षविघ्नकरं भवेत् उपेक्षा नैव कर्तव्या घोरपापस्य भाति मे स्वदेहेन न भुक्तं चेन्न भवेत्तस्य निष्कृतिः इति निश्चित्य मनसा तद्भोगार्थं समुद्यतः निष्कृत्यर्थं हि पापस्य यास्ये वाराणसीं पुरीं भोक्ष्येऽघं तत्र युष्माभिः रक्षाकार्याप्रयत्नतः सर्वपापक्षयकरी पुरी वाराणसी श्रुता पुराणादौ भवन्तोतः मां नयन्त्वविलम्बितम् शिष्याणामत्र युष्माकं कः समर्थो वने मम
कोऽङ्गीकरिष्यति वचो दुःखोदर्कं वदन्तु माम् इति श्रुत्वा गुरुवचो गुरुसेवाविशारदः तेषां मध्ये दीपकाख्यः सच्छिष्यो गुरुसम्मतः गुरुं नत्वा वदत् स्वामिन् निजपापं न शेषयेत् देहनाशकराघस्य शीघ्रं कार्या प्रतिक्रिया वेदधर्मावदच्छिष्य यावद्देहो दृढो नृणां तावत्पापक्षयः कार्यः भवेदग्रे विशोपमः तीर्थसेवाथवा प्रायश्चित्तं कृच्छ्रादिकं महत् रोगादिभोगो देहेन नान्यथा पापनिष्कृतिः स्वयमेवात्मनः पापं भोग्यं देवोऽथवा ऋषिः ज्ञानी वापि न शक्नोति त्यक्तुं भोगं विनैव तत् दीपकस्वगुरुं प्राह यदुक्तं सत्यमेव तत् शक्त्या सेवां करिष्यामि स्वामिन्नाज्ञातुमर्हसि दीपकस्य वचः श्रुत्वा वेदधर्मा तमब्रवीत् गलत्कुष्ठी भविष्यामि पङ्गुरन्धश्च पापतः 21 वर्षाणि गलत्कुष्ठं भविष्यति ईदृशं रक्षितुं शक्तश्चेदङ्गीकुरु पुत्रक दीपकः प्राह कुर्वेऽहं भवत्पापस्य निष्कृतिम् 21 वर्षाणि कुष्ठोऽन्धोऽपि भवाम्यहम् भवत्पापक्षयं स्वामिन् करिष्ये मम वर्ष्मणा स्फुटमाज्ञापयेत्युक्त्वा भक्त्या तच्चरणे ग्रहीत इति श्रुत्वा वचस्तस्य वेदधर्मा महामुनिः प्रहृष्टस्तं पुनः प्राह गतिं पापस्य मे शृणु स्वयमेवात्मनः पापं भोक्तव्यं खलु शिष्यतत् स्वशिष्यादिप्रतिनिधिद्वारा पापक्षयो नहि अत एवाहमेवाघं मम भोक्ष्ये स्ववर्ष्मणा 21 वर्षाणि रक्ष मां यदि रोचते यः पीड्यतेऽत्र रोगेण तत्कष्टादधिकं खलु सेवकस्यापि कष्टं तत्त्वं भविष्यसि कष्टभाक् इदं पूर्वं मयोक्तं ते भोक्ष्ये स्वाङ्गेन पातकम् शक्तोऽसि चेत् पुरीं नीत्वा काशीं मां परिपालय अहं तवोपकारेण काश्यां भुक्त्वा स्वपातकं भूत्वा विपापो यास्यामि शाश्वतं पदमव्ययम् दीपकस्वगुरुं प्राह त्वानेष्ये वश्यमेव ताम् काशीं सेवां करिष्यामि विश्वनाथसमो भवान् कले दृढमतिः शिष्यः सेवामाश्रित्य तं गुरुम् आदाय प्रापतां काशीं तारकां मणिकर्णिकां नीत्वा गुरुं कम्बलाश्वतरसान्नमवासयत् वेदधर्मापि सन्तुष्टः तस्थौ भुञ्जन् अघं स्वकम्
ಸ್ನಾತ್ವಾ ಮಹಾಮುನಿಸ್ತತ್ರ ಪ್ರಣಮ್ಯ ಮಣಿಕರ್ಣಿಕಾಂ ಪೂಜಯಿತ್ವಾ ವಿಶ್ವನಾಥಂ ಸ್ವಾರಬ್ಧಂ ಭೋಕ್ತುಮಾರಭತ್ ಗಲತ್ಕುಷ್ಠಾಭಿಭೂತಃ ಸ ನೇತ್ರಹೀನೋತಿ ದುಃಖಿತಃ ವೇದಧರ್ಮಾಭವದ್ಭಕ್ತ್ಯಾ ಸಿಷೇವೆ ದೀಪಕೋಪಿತಂ ವ್ಯಾಪ್ತಂ ಕುಷ್ಠೇನ ಸರ್ವಾಂಗಂ ತಸ್ಯ ಪೂಯಾಸ್ರದೂಷಿತಂ ಕೃಮಯೋಪ್ಯಭವನ್ ಗಾತ್ರೇ ಸ್ಮೃತಿರ್ನಷ್ಟಾಸ್ಯ ದುಃಖತಃ ಸಂದೀಪಕೋಪಿ ಭಿಕ್ಷಿತ್ವಾ ಗುರವೇನ್ನಂ ದದೌ ಮುದಾ ವಿಶ್ವನಾಥಸ್ವರೂಪಂ ತಂ ಮತ್ವಾ ಭಕ್ತ್ಯಾಭಿಪೂಜ್ಯ ಚ ರೋಗೇಣ ಪೀಡಿತಾ ಲೋಕೆ ಸಾಧವೋಪಿ ಗತತ್ರಪಾಃ ಕ್ರೂರಾ ಭವಂತಿ ಹಿ ಮುನಿಃ ಶಾಂತೋಪಿ ಕ್ರೂರತಾಂ ಗತಃ ಶಿಷ್ಯೇಣ ಭಿಕ್ಷಿತಂ ಸ್ವನ್ನಂ ಭಕ್ತ್ಯಾ ದತ್ತಮಪಿ ದ್ವಿಜಃ ನ ಭುನಕ್ತಿ ಕ್ಷಿಪತಿ ಕೌ ಸ್ವಲ್ಪಂ ಮತ್ವಾತಿ ಕೋಪನಃ ಅಪರೇಹನಿ ಶಿಷ್ಯೇಣ ಬಹ್ವನ್ನಂ ಹಿ ಸಮಾಹೃತಂ ಕಿಂಚಿತ್ ಜಗ್ಧ್ವಾತ್ಯಜತ್ ಕೋಪಾನ್ನಮಿಷ್ಟಂ ನೇಷ್ಟಮಿತ್ಯಸೌ ಪಕ್ವಾನ್ನಾನಿ ಸುಮಿಷ್ಟಾನಿ ಕಸ್ಮಾನ್ಮಹ್ಯಂ ನ ದಾಸ್ಯಸಿ ಇತಿ ಕ್ರುದ್ಧೋ ಯಯಾಚೇತಂ ಶಾಕಪಾಕಾದ್ಯನೇಕಶಃ ಅಪರೇಹನಿ ಭಿಕ್ಷಿತ್ವಾ ತಥೈವಾಹೃತಮಪ್ಯಸೌ ಶಿಷ್ಯಾಯ ಶಿವವಾಕ್ಯಾನಿ ಜಗಾದಾತಾಡಯಚ್ಚತಂ ಕದಾಚಿತ್ತು ಗುರುಃ ಪ್ರೀತಃ ಪ್ರಾಹ ಶಿಷ್ಯಶಿಖಾಮಣೇ ಜ್ಞಾನರಾಶೇ ಮನ್ನಿಮಿತ್ತಮನುಭೂತಮಕಂ ತ್ವಯಾ ಸದ್ಯೋಪಿ ಪುನರಪ್ಯಾಹ ತ್ವಂ ಮಾಂ ವ್ಯಥಯಸಿ ದ್ರುತಂ ಗಚ್ಚ ಶಶ್ವತ್ ಪೂತಿಗಂಧಿಕ್ಷಾಲನಂ ನ ಕರೋಷ್ಯತಃ ತುದಂತಿಮಕ್ಷಿಕಾಸ್ತಾಃ ಕಿಂ ನ ವಾರಯಸಿ ದೀಪಕ ಇತಿ ಶ್ರುತ್ವಾ ತಥೋದ್ಯುಕ್ತಂ ಪ್ರಾಹ ಭಿಕ್ಷಾಂ ನರಾಸಿ ಕಿಂ ಇತಿ ಪಾಪೋತ್ಥರೋಗೇಣ ಪೀಡಿತಃ ಸ ಗುರುಸ್ತದಾ ವಿಪರೀತಂ ವಚಃ ಪ್ರಾಹ ಪಾಪಸ್ಯ ಹಿ ಗತಿಸ್ತ್ವಿಯಂ ಅಧಿಕಂ ಪಾತಕಂ ತತ್ರ ದೈನ್ಯಮಾತ್ಸರ್ಯದುಷ್ಟತಾಃ ವಸಂತಿ ಪಾಪರೂಪೀ ಸ ನ ಜಾನಾತಿ ಶುಭಾಶುಭಂ ಯೋ ದೈನ್ಯೇನಾತಿ ದುಃಖೇನ ಪೀಡಿತೋ ಭಾಷತೆನ್ಯಥಾ ಉನ್ಮತ್ತವತ್ಸ ವಿಜ್ಞೇಯಃ ಪಾಪರೂಪೀ ನ ಸಂಶಯಃ ಕಷ್ಟಾನ್ಯಷ್ಟಾದಶರುಜಾಂ ದುಃಖದಾನಿ ಚ ತೇಷು ತು ಗಲತ್ಕುಷ್ಠಂ ಮಹಾಕಷ್ಟಂ ಯತೋಯಂ ಮುನಿರೀದೃಶಃ ತಥಾಪಿ ತಸ್ಯ ದೋಷಾನ್ ಸ ಶಿಷ್ಯೋ ನಾಧಾತ್ ಸ್ವಮಾನಸೇ ಮತ್ವೇಶ್ವರಂ ಸಿಷೇವೇತಂ ಭರ್ತ್ಸಿತೋ ವಾರಿತೋಪಿ ಸಹ ಯಥಾ ಯಥಾ ಯಾಚತೆ ಸ್ಮೈ ಭಿಕ್ಷಿತ್ವಾದಾತ್ ತಥಾ ತಥಾ ಯಥೇಶ್ವರೋ ಮಹಾವಿಷ್ಣುಃ ತಥಾ ಸಾವಿತ್ಯಮನ್ಯತ ನಾಚರತ್ತೀರ್ಥಯಾತ್ರಾಂ ಸ ಕಾಶೀಕ್ಷೇತ್ರೇ ವಸನ್ನಪಿ ಗುರುಸೇವಾರತೋ ದೇವಯಾತ್ರಾರ್ಥಮಪಿ ನಾಗಮತ್ ನ ದೇಹರಕ್ಷಣಂ ಚಾಪಿ ಚಕ್ರೇ ಗುರುಪದಾಶ್ರಿತಃ ಗುರುಂ ತ್ರಿಮೂರ್ತಿಂ ಮತ್ವಾ ಸ ನಿತ್ಯಂ ನಾನ್ಯಮಭಾಷತ
सोढ्वापि निष्ठुरं वाक्यं गुरोः सन्तुष्टमानसः यथा यथा मनस्तस्य चचार स तथा तथा एवं तं दीपकं सन्तं सुप्रसन्नः पिनाकधृक् उपागत्याब्रवीद्वत्स प्रीतोऽस्मि वरयेप्सितम् सद्भक्ताहो महाज्ञानिन् कुलदीपकदीपक प्रसन्नोऽस्म्याधुनाभीष्टं वरं वरय सुव्रत सन्दीपक उवाचेश मृत्युञ्जय गुरुं त्विदम् अपृष्ट्वा व्योमकेशाद्य नादास्यामि वरं वरम् इत्युक्त्वा स्वगुरुं गत्वा विनयावनतोऽब्रवीत् विश्वनाथः प्रसन्नो मे वरं दातुमुपागतः यद्याज्ञा भवतो रोगशान्त एथ ततो वरम् आदास्ये तद्वरादेव रोगशान्तिर्भविष्यति इति दीपकवाक्यं स श्रुत्वा क्रुद्धोऽब्रवीन्मुनिः श्रान्तोऽसि किं न सम्प्रार्थ्य व्याधिशान्त्यै ममेश्वरः विना भोगेन शिष्यात्र न निवर्तेत पातकम् वरेण प्रतिबद्धं चेत् भोक्तव्यं तद्भवान्तरे इति शास्तीह शास्त्रं तद्भोग्यमत्रैव जन्मनि क्षालयित्वापि चेच्छिष्टं पातकं मोक्षविघ्नकृत् इति श्रुत्वा गुरोर्वाक्यं स शिष्यो दीपको गुरुम् आज्ञाप्रमाणमित्युक्त्वा ययौ यत्रेश्वरस्थितः आगत्य प्राह विश्वेशं किं कर्तव्यं वरेण मे मतो गुरोर्न मनसः स्वीकार्योऽद्य कथं वरः इति श्रुत्वा व्योमकेशः प्राप्य निर्वाणमण्टपम् देवानां शृण्वतां विष्णोरग्रे तत्प्राह विस्मितः उवाच शङ्करं विष्णुः कः शिष्यः को गुरुः कुह निवासमेतयोर्ब्रूहि विस्मयो मे भवन्महान् ईश्वरः प्राहतं विष्णुमाश्चर्यं दृष्टमद्य मे दीपको बालकस्त्वेको गुरुभक्तिविधारकः गोदावरीतीरवासी वेदधर्माख्यतापसः तत्सेवानिरतो श्रान्तं दीपको भक्तिदीपकः तत्तुल्यो नेक्षितो लोके गुरुभक्तिपरायणः तं दृष्ट्वैव वरं दातुं जाता प्रीतिरतीव मे विष्णोः सवारयामास वरं दातुं गतं हि मां गुरुणा ज्ञानदत्तातः परिभाव्य वरं जगौ दिव्यकोटिसहस्राब्दान् तपस्यन्ति महर्षयः नक्तं दिवं सुकष्टेन संस्थितास्ते वरार्थिनः तादृशान् तापसान् योगीन् उपेक्ष्य त्वं प्रसह्य मे कुतो दित्से वरमिति स चोक्त्वा नाददे वरम् तनुं मनो वचस्तस्मै समर्प्य गुरवे निशम् सेवते दीपकः साक्षात् त्रिमूर्त्यात्मेति वीक्ष्यतम्
माता पिता सुराः सर्वे गुरुरेव ममेति सः निश्चित्यानुदिनं प्रीत्या गुरुसेवारतोऽस्ति सः तद्गुणान् कति वक्ष्यामि सोऽविद्याध्वान्तदीपकः गुरुसेवादरो नित्यं दीपकः कुलदीपकः धर्मो ज्ञानं यशः सर्वं गुरुरेवेति निश्चितः भेजे तच्चरणे प्रीत्या दीपकः कुलदीपकः इति विश्वेशवचनं श्रुत्वा शाङ्गधरो गुरुं शिष्यं यथा श्रुतं तं च त्वरयामास वीक्षितुम् आगत्य दृष्ट्वा विश्वेशकथितादपि चाधिकं तस्य भक्तिप्रकारं स तुष्टो भूद्भक्तवत्सलः विष्णुर्दीपकमाहूय हृषीकेशो वदत्तदा तुष्टोऽस्मि गुरुभक्त्या ते वरं वरय सुव्रत उवाच दीपको विष्णो कामद्भक्तिस्त्वयेक्षिता किमर्थं मे हृषीकेश वरं दास्यस्य निच्छते मुनयो दिव्यकोट्यब्धानरण्ये तपसि स्थिताः तानुपेक्ष्य वरं दित्से तपोहीनाय मे कुतः नारायण त्वद्भजनं न मे कृतं नारायण त्वत्स्मरणं न मे कृतं नारायण त्वन्न वरं वृणोम्यहं दातुं प्रसह्यापि न योग्यता मम हरिः प्रगल्भामिति दीपकोक्तिम् आकर्ण्य नारायण आपतुष्टिम् तद्भक्तिसम्मोहनमोहितात्मा तं दीपकं प्राह जगद्धितात्मा त्वया निर्वाणपरमा गुरुभक्तिः कृता परा तया तुष्टोऽस्मि सा भक्तिर्ममैव कुलदीपक यो नरो गुरुभक्तोऽसौ मम भक्तो न संशयः तदधीनोऽस्मि सततं दास्येऽभिलषितं वरं मद्भक्तास्तेऽपि विज्ञेया ये माता पितृसेवकाः या पतिं भजते साध्वी सापि भक्ता ममैव हि विज्ञेयः सोऽपि मद्भक्तो यो विद्वद्विप्रसेवकः तपस्वी यति योगीश भजका मम इति प्रगल्भवचनं विष्णोराकर्ण्यदीपकः प्रणम्यतं विनीतोऽसौ प्राब्रवीच्छृणु सादरं शृणु विष्णोः हृषीकेश निश्चयो मनसो मम वेदशास्त्रादिमीमांसा दाता नो गुरुरेव हि गुरोस्तु सर्वविज्ञानं ततोऽधीनास्त्रिमूर्तयः किं नोऽनन्येन देवेन देवोऽस्माकं हि सद्गुरुः सर्वे देवाश्च तीर्थानि सत्यं सद्गुरुरेव नः अस्माकं परमार्थोऽपि किं दूरे विद्यते वद सिद्धाश्च योगिनश्चापि ज्ञानिनो न गुरुं विना येन ज्ञानं गुरोर्लब्धं सुदूरोऽस्येश्वरोऽस्ति किम् विष्णो त्वं यं वरं दित्से तं गुरुर्नापि दास्यति गृहस्थं दूरतस्त्यक्त्वा कोऽन्वेष्टुं यात्यहो बहिः
एवं सुहार्दां सतु दीपकोक्तिं श्रुत्वा महाविष्णुरवापतोषम् तमब्रवीत् शिष्यशिखामणे त्वं धन्योऽसि मे प्राणसखोऽसि बाल त्वद्भक्तिबद्धोऽस्म्यत आगतोऽस्मि वरं कमप्यङ्गवृणीष्वदास्ये समागतः प्रागिह विश्वनाथो दातुं वरं चापि ततोऽहमाप्तः वरं वृणीष्वतोषार्थम् आवयोरेकरूपयोः अभीष्टं ते प्रदास्यामि वशवर्ती तवास्म्यहम् दीपकः प्राह भो विष्णो वरं दातुं यदीच्छसि गुरौ ममाधिका भक्तिर्वर्धत्वयुत्तरोत्तमम् गुरुस्वरूपविज्ञानं तद्भक्तिः प्रेमलक्षणा भवत्वेवं वरो देयो नादेयोतः परः परः इत्युक्त्वा पदलोग्नोऽभूत् शाङ्गपाणिरुवाच तम् सन्तुष्टोऽस्मि मम प्राणसखस्त्वं कुलदीपक विहिता गुरुभक्तिर्या तेन तीर्णोऽसि पश्यसि इहैव च परं ब्रह्म शृण्वन्यदपि दीपक धर्मेण लौकिकधिया परबुद्ध्यापि सद्गुरुम् उत्कृष्टमनसा वापि भज भक्त्या स्तुतिं कुरु यदा यदा निजगुरुं त्वं भक्त्या स्तौषि दीपक तेन तुष्टो भवामीह स्तुतिः सापि ममैव हि ये वेदपाठका लोका ये साङ्गश्रुतिचिन्तकाः वेदान्तवाक्यरसिकाः पर्यवस्यन्ति सद्गुरौ वदन्ति वेदसिद्धान्ते ये परं ब्रह्म सद्गुरुं ते मत्प्रिया भजततो गुरुं ते देवतावशे गुरुरित्यक्षरद्वन्द्वं केवलं सोऽमृतार्णवः तस्मिन् क्षणं निमग्नस्य त्रितापानिर्दहन्ति किं सद्गुरुस्मरणं यस्य चित्ते पूज्यः स सर्वतः गुरुनामसुधापानं यस्य सोऽप्यमरो भवेत् यदा मम शिवस्यापि ब्रह्मणो ब्राह्मणस्य वा अनुग्रहो भवेन्नृणां लभ्यते सद्गुरुस्तदा मयाथवेश्वरेणापि दीयते ब्रह्मणा वरः गुरुणा दीयते सोऽपि त्रिमूर्त्यात्मा गुरुस्ततः इत्युक्त्वा दीपकं विष्णुर्जगामस यथागतम् कले शृणु महात्मानं विद्धि सद्गुरुसेवकम् एवं लब्धवरो विष्णोः दीपको गुरुसम्मुखम् आगत्य तं ननामाथ सर्वज्ञः प्राहतं गुरुः वद शिष्यः हृषीकेशः त्वया सम्भाषितः किल किं ते ददौ त्वया किं वा याचितं हि मदात्महृत् दीपकः प्राहतं दत्तो हृषीकेशेन मे वरः अनिच्छतेऽपि हि भवत्पादभक्तिरचञ्चला तात्पर्येण भवत्पादसेवायुष्मत्पदाब्जयोः दृढभक्तिरिति स्वामिन्वरो मे विष्णुनार्पितः इति शिष्यवचः श्रुत्वा सन्तुष्टः स गुरुस्तदा
प्रसन्नः प्राह सुचिरं जीवकाशीपुरीं वस सिद्धयस्त्वद्वचोधीना निधयोद्वारि सन्तु ते त्वदधीनो विश्वनाथो भूयात् सन्तोषतो मम स्मरिष्यन्ति जनाये त्वां तत्कष्टं नाशमेष्यति नन्दन्ति पुत्रदाराद्यैस्ते त्वत्स्मरणमात्रतः इत्युक्त्वा दीपकं सोऽपि वेदधर्मा महामुनिः विपापो विरजो दिव्यदेहस्तत्क्षणमाबभौ परीक्षितुं शिष्यभावं बुद्ध्या कुष्ठीवसोऽभवत् यस्तापसो महाज्ञानी पापशङ्काकुतोऽस्यतु मुनिः काशीपुरीं यातो लोकानुग्रहकाङ्क्षया श्रीकाशीक्षेत्रमहिमा नैकजन्माघसङ्घहृत् इति दर्शितमेतेन ये काशीवासतत्पराः अधर्मनिरता वापि नास्ति तेषां पुनर्भवः एवं श्रीमद्गुरुवरमहाशिष्य सत्कीर्तिरुक्ता शीतक्ष्माभृत्पय उदधि जावल्लभौदार्ययुक्ता तिष्यायापि प्रतिवचनतः पद्मजातेन चोक्ता सूतेनाथो शुनकसुतमुखर्षिभ्य एषाप्यनूक्ता एवं ब्रह्मवचो निशम्य सकलिर्नत्वा तदुक्तं मुदा मूर्ध्नाधाय भुवं ततस्मचरति ब्रह्मोक्तवत्सर्वदा सिद्धः प्राह स नामधारकगुरौ यस्यास्ति भक्तिर्वरा तीर्त्वाश्वेव भवां बुधिं वरगतिस्तेनैव लब्धा चिरात् यत्र कुत्र दृढा भक्तिर्यदा यस्य महात्मनः तत्र तत्र महादेवः प्रकाशमुपगच्छति भक्तिर्यस्य निजे गुरौ हरिहरब्रह्मात्मबुद्ध्या स्थिरा यो वाचा मनसा निशं सुवचसा संसेव्यते सोचिरात् ईशानुग्रहपात्रमेव भवति क्षिप्रं यथा दीपकः श्रीशस्तद्वशवर्तितां चरति यस्वीयेष्टधीदीपकः गङ्गाधरस्य तनयो हि सरस्वतीति ख्यातः प्रणम्य विनतोऽर्थयति स्म सर्वान् श्रोतॄन् शिशूक्तिवदिदं मम वाक्यमत्र न्यूनं सुपूर्णमधुनास्तु भवत्प्रसादात् स्वस्ति श्रीसिद्धनामधारकसंवादरूपेण सरस्वत्याख्यगङ्गाधरात्मजविरचित नरसिंहसरस्वत्युपाख्यानसंज्ञित महाराष्ट्रभाषान्वित गुरुचरित्रसमानार्थायां वासुदेवानन्दसरस्वतीयतिविरचितायां श्रीगुरुसंहितायां ज्ञानकाण्डे द्वितीयः